नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। यदि अनधिकृतरीत्या सार्वजनीनस्थलेषु नामनीयफलकानि स्थापयित्वा न्यायालयनिर्देशाः लङ्घयति तर्हि न्यायालय अलक्ष्यनिर्णयाः स्वीकरिष्यन्तीति उच्चन्यायालय अधिकृताः विज्ञापनम् अकुर्वन्। अनन्तपुरी कोल्लम मण्डलेषु पुनरपि न्यायालयनिर्णयं विरुध्य अनधिकृतरीत्या नामनीयफलकानि स्थापितानि इति पश्चात्तले एव उच्चन्यायालय न्यायाधीशः श्री देवन रामचन्द्रन् महोदयः एनं निर्णयम् अकरोत्। एतत् विषये तमिळ्नाडुराज्ये राज्यन्यायालयेन पूर्वमेव कर्शननिर्देशः कृतः इति सः निरीक्षितवान् अस्ति। विविध राष्ट्रीयसङ्घाः, धर्मस्थापनानि, व्यापारीसङ्घाश्च अनन्तपुरी कोल्लम मण्डलयोः अनधिकृतनामनीयफलकानि स्थापितवन्तः सन्ति। केरळसर्वकारः न्यायालय अधिकृतैः कृतानि निर्णयानि कथं कुर्वन्तीति आवेदनीयम्। अनधिकृत नामनीयफलकानि परिसरात् समीपात् च निष्कासनं करणीयम् इति च सः निरदिशत्। केरळसर्वकारस्य शतदिनकर्मपद्धतेः भागभाक्त्वे सम्पत्स्यमानां विविधपद्धतीनां प्रारम्भः केरळभक्ष्यवितरणसङ्घेन आविष्कृतः अस्तीति भक्ष्यवितरणमन्त्री श्री अनूप जैकब महोदयः प्रास्तौत्। अर्धलक्षं रेशन कार्ड स्वामिभ्यः आगस्ट् मासात् आरभ्य निःशुल्कभक्ष्यवितरणं कर्तव्यम्। अस्याः पद्धतेः उद्घाटनं च मुख्यमंत्री श्री वी.डी. सतीशन् महोदयः निर्वक्ष्यति इति च सः प्रस्तौति स्म। आगस्ट् मासात् आरभ्य सर्वेभ्यः रेशन कार्ड स्वामिभ्यः मृत्तैलं च वितरणं करिष्यति। भक्ष्यवस्तुवितरणयान स्वामिनां शिष्टसंख्या वितरणं सेप्टेम्बर् मासात् करिष्यति इति च भक्ष्यमंत्री श्री अनूप जैकब महोदयः प्रास्तौत्। धन्यवादः।